श्रीमद् रामायणी आदि काव्ये बालकाण्डे चतुश्चत्वारिंशत्सर्गः स गत्वा सागरं राजा गङ्गायानुगतस्तदा प्रविवीशतलं भुवेर्यत्र ते भस्मसत्कृताः भस्मं यथाप्नुते राम गङ्गाया सलिलेन वै सर्वलोकप्रभुर्ब्रह्म राजानमिदमब्रवीत्तु तारिता नरसार्दूलदिवं याताश्च देववतु षष्टिपुत्रसहस्राणि सगरस्य महात्मनः सागरस्य जलं लोके यावस्तास्यति पार्थिव सगरस्यात्मजास्तावः स्वर्गे स्थास्यन्ति ते भवतु इयं च दुःखिता ज्येष्ठा तव गङ्गा भविष्यति त्वत्कृते न च नाम्नाथ लोके स्थास्यति विश्रुता गङ्गा त्रिपदगा राजन् दिव्या भागीरथीति च त्रीन् पथो पापयन्तीति ततस्त्रिपदगा स्मृता पितामहानां सर्वेषां त्वमत्र मनुजाधिपा कुरुष्व सलिलं राजन् प्रतिज्ञामपवर्जया पूर्वकेन हिते राजं तेनाति यशसा तदा धर्मीणां प्रवरेणापि नैष प्राप्तो मनोरथः तथैवां सुमता तातलोके प्रतिमतेजसा गङ्गां प्रार्थयता नेतुं प्रतिज्ञानापवर्जिता राजर्षिणा गुणवता महर्षिसमतेजसां मत्तुल्यतपसा चैव क्षत्रधर्मस्थितेन च तिलीपेन महाभाग तव पित्रातितेजसा पुनर्न शङ्किता नेतुं गङ्गां प्रार्थयता नखां सा त्वया समतिक्रान्ता प्रतिज्ञा पुरुषर्षभा प्राप्तोऽसि परमं लोके यसः परमसम्मतं यश्च गङ्गावतरणं त्वया कृतमरिन्दम अनेन च भवान् प्राप्तो धर्मस्यायतनं महतो नवयस्वत्वमात्मानं नरोत्तमसतोचिते सनिले पुरुषव्याघ्रशुचिपुण्यफलोभव पितामहानां सर्वेषां कुरुष्व सलिलक्रियां स्वस्तितेस्तु गमिष्यामि स्वं लोकं गम्यतां रूपा इत्येवमुक्त्वा देवी सर्वलोकपितामहः यथा गतं तथा गच्छतेव लोकं महाय साकां भगीरथोऽपि राजन्ति कृत्वा सलिलमुत्तमम् यथा क्रमं यथा न्यायं सा गणानां महायसाकां कृतोदकः शुचिः राजा स्वपुरं प्रविवेशकां संवृद्धार्थो रघुश्रेष्ठ स्वराज्यं प्रशशासकां प्रमुमोदक लोकस्तं नृपमासाद्य राघवां नष्टशोकः संवृद्धार्थो बभूव विगतज्वरकां येषति रामगङ्गाया विस्तरोऽभिहितो मया स्वस्ति प्राप्नुहि भद्रं ते सङ्ख्याकालोऽति वर्तते धन्यं यशस्यमायुष्यं पुत्रं स्वर्गमतीव च यस्रावयति विप्रेषु क्षत्रियेष्वितरेषु च प्रीयन्ते पितरस्तस्य प्रीयन्ते दैवतानि च इदमाख्यानभव्यग्रो गङ्गावतरणं शुभं यशृणोति च काकुस्स सर्वान् कामानवाप्नुयात् सर्वे पापाः प्रणश्यन्ति आयुः कीर्तिश्च वर्तते इत्यार्षे श्रीभद्रावायणी आदिकाव्ये बालकाण्डे चतुश्चत्वारिंशत् सर्गः।